लोकसारङ्गसुतन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजयस्तुर्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाव्रतो महागर्भो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृतांशो कृतवो सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजितः नैवलो दुर्बलो स्वस्थः चानुन्द्राद्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहद्वृषस्थूलो गुणभृङ्गिर्नो महान् अद्भुतस्वदृतस्वाश्च प्राग्वंशो वंशवर्धनः भारभृत्कलितो योगी योगी सर्वकामदः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य धर्मपरायणः अभिप्रायः प्रियार्थौ प्रियक्तो प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्भुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो भुतगोप्ता सुखदो नैकलोग्रजः अनिर्विघ्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्तिदः स्वस्ति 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 दक्षिणः अरौद्रः कुण्डली चक्रे विक्रमोर्तिकशासनः शब्दाधिकशब्दसः शिशिरः सर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणं क्षमिनाम्बरः विद्वत्तमो वेदभयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः